I welcome you all. Myself, Professor Dr. Rajendra Deshpande, would like to welcome you all in this interesting audio video session. And this session is regarding Charaka Samhita reading with Sandhi Vigraha, project by myself, Professor Dr. Rajendra Deshpande, and expert in the reading, Dr. Yogita Jamdade Madam. So today we will start with the Charaka Samhita Chikitsa Sthan Chapter 2 Vajikarana Adhyay Pad 2. That is the Asikt Kshirikam Vajikarana Padam Vakhyasya Maha. So let us start to read this particular chapter with Sandhi Vigraha. आत्मगुप्ता फलम माशान खर्जुराणी शतावरी
शृंगाटकानि मृद्विकां साधये प्रसुतम उन्मितम क्षीरप्रस्थम जलप्रस्थम एतत् प्रस्थम अवशेषितम शुद्धेन वाससा पूतम योजये प्रसुतैः त्रिभिः शर्करायाः तुगाक्षिर्याः सर्पिशः अभिनवस्य च तत् पायेत सक्षौद्रम् षष्टिकम् अन्नं च भोजये जरा परिताः अपि अबलो योगेन अनेन विन्दति नरः अपत्यं सुविपुलं युवा एव च स दृश्यति इति अपत्यकरः सुरसः नाउ अबाउट ऋष्य क्षीर खर्जुरी मस्तकं माशान पयस्यां च शतावरीं खर्जुराणि मधुकानि नुद्विकां अजडाफलं फल उन्मितानि मतिमान साधये सलिल आणके तेन पाद अवशेषेण क्षीरप्रस्थं पिपाचये क्षीरशेषेण तेन अद्यात् घृत आढ्यं षष्टिक ओदनं सशर्करेण संयोग एष ऋष्यः परं स्मृतः इति ऋष्य क्षीरम् ऋष्य घृत जीवक वृषभकौ मेधां जीवन्तीं श्रावणी द्वयम् खजुरं मधुकं द्राक्षां पिप्पलीं विश्वभेषजं शृंगाटकं विदारिं च नवं सर्पिः पयोजलं सिद्धं भूत अवशेषं तत् शर्करा क्षौद्र पादिकं षष्टीक अन्नेन संयुक्तं उपयोज्यं यथाबलं ऋष्यं बलं सॉरी ऋष्यं बल्यं च वर्ण्यं च कंठ्यं रूम्हणं उत्तमं इति ऋष्यकृतं ऋष्य दधिसर प्रयोग दध्ना सरं शरत चंद्र सन्निभं दोषवर्जितं शर्करा क्षौद्र परिचयी तुगाक्षिरिया च बुद्धिमान युक्त्या युक्तं ससूक्ष्मेलं नवे कुंभे शुचौपटे मार्जितं प्रक्षिपे शीते घृत आढ्ये षष्टिक ओदने पिबेत मात्रां रसालायाः तं भुक्त्वा षष्टिक ओदनं वर्ण स्वर बल उपेताः उमान तेन रुषायते ऋष्यो दधिसर प्रयोगः ऋष्य पूपलिका चंद्र अंशु कल्पं पयसा घृत आढ्यं षष्टिक ओदनं शर्करा मधुसंयुक्तं प्रयुञ्जानो रुषायते इति ऋषाः षष्टिक ओदन प्रयोगाः ऋष्य पूपलिका तप्ते सर्पिषि नक्र अंडं ताम्र चूडा अंडमिश्रितं युक्तं षष्टिक चूर्णेन सर्पिषः अभिनवेन च पक्त्वा पूपलिकाः खादे वारुणी मंडपो नराः य इच्छेत् अश्ववत् गन्तुं प्रसेक्तुं गजवत् च यः इति ऋष्य पूपलिकाः भवतः च अत्र एतैः प्रयोगैः विधिवत् वपुष्मान् वीर्य उपपन्नः बलवर्ण युक्ताः हर्ष अन्वितो वाजिवत् अष्टवर्षो भवेत् समर्थः च वरांगनासु यत् यच्च किंचित् मनसः प्रियं स्यात् रम्या वनान्ताः कुलिनानि शैलाः इष्टाः स्त्रियो भूषण गन्धमाल्यं प्रिया वयस्याः च तत् अत्र योग्यम् तत्र श्लोकः आसिक्त क्षीरिके पादे ये योगाः परिकीर्तिताः अष्टौ अपत्य कामैः ते प्रयोजाः
इति अग्निवेश कृते तंत्रे चरक प्रतिसंस्कृते चिकित्सा स्थाने वाजीकरण अध्याये असिक्त क्षीरिको नाम वाजीकरण पादो द्वितीयः। टू कंक्लूड इन चरक संहिता चिकित्सा स्थान द्वितीय अध्याय द्वितीय पाद चरक हैज इंक्लूडेड eight preparations all together as a vajikara. Thank you. We will meet you in the next audio session. Thank you very much, madam. Myself, Professor Dr. Rajendra Deshpande, also would like to the listeners who are listening this very interesting audio videos, that is Charaka Samhita Chikitsa Sthana, Chapter 2, Vajikarana Pad 2, Asikta Chariko Nama Vajikarana Pad. Sandhi Vigraha reading is definitely useful to understand the subject more confidently. So, my dear friends, from first year BMS, second year BMS, third year BMS, whoever you are, you must try to listen this particular Sandhi Vigraha, which will be all the time helpful for your medical practice. So, I am thankful for you. I request all of you to share this video, like this video. Please give me the feedback on my mobile WhatsApp number 9226810630. Myself, Professor Dr. Rajendra Deshpande, would like to thank you all. If anybody is interested to get Charak Chikitsasthan Sandhi Vigraha Chapter 1 to Chapter 30, all the audios together, they can WhatsApp me, because we have a facility to give the paid these particular audios to the interested students. Thank you very much. All the best. Take care. Thank you very much. I wish you all the best, my dear friends. I wish you